ॐ श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहर्तिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते नामधातुप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र दशमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे तत्र आदौ तावत् अनुनासिकस्य क्विज्झलोः क्ङिति इति सूत्रस्य अन्तर्गतत्वेन मन्था इव आचरति इत्येतस्मिन् अर्थे मथीनति इति उदाहरणं तत्र पठितम्। ततः ऋभुक्षामात् क्षन्तव्यः ऋभुक्षाः इव आचरति इति ऋभुक्षीणति। ततः द्यौरिव आचरति इति देवति। माधवमते अन्यमते तु द्यवति इति भवति इत्युक्तम्। ततः क इव आचरति कति। ततः अत्रैव केचन विचाराः प्रवृत्ताः, लिटि विशेषाः केचन प्रवृत्ताः। हरदत्तस्तु चकौ इति रूपं कथयति, माधवस्तु अणिल्लोपौ यङ्यणगुणवृद्धिः दीर्घेभ्यः पूर्वविप्रतिषेधेन इति तत्र वचनात्, नाम एतत् वार्तिकवचनात् अणलिवृद्धिं बाधित्वा अतोलोपात् चक इति रूपमाह। अतः अत्र हरदत्तमाधवयोः कश्चन मतभेदः दृश्यते। ततः स्व इव आचरति, सस्वौ सस्व इति लिटि अपि तयोः भेदः भवत्येव। ततः तत्र उक्तं यत्तु स्वामास स्वाञ्चकार इति तद अनाकरमेव, नाम तत्तु न युज्यते। ततः परं तत्र भृशादिभ्यो भुव्यच्वेरलोपश्च हलः इति सूत्रं वयं पठितवन्तः। पठ्यमानं च इदं सूत्रं वर्तते। सूत्रस्य अर्थः दृष्टः। अभूततद्भावविषयेभ्यः भृशादिभ्यः भवत्यर्थे क्यं स्यात् हलन्तानाम् येषां लोपश्च। भृशादिगणे के शब्दाः भवन्ति तदपि अस्माभिः पठितं। ततः अभृशः भृशो भवति, भृशायते इति पठितं। तत्र विशिष्टस्य अर्थस्य लाभः भवति, नाम अभूततद्भावस्य अत्र अर्थस्य प्राप्तिः भवति। तत्र युक्त्या सः अर्थः अत्र आसाद्यते। तत्र उक्तम् अच्वेः इति पर्युदासात् अभूततद्भावे इति वक्तव्यम् इति लब्धम् इति उक्तम्। तेनेह न क्वदिवा भृशा भवन्ति, अत्र अभूततद्भाव एव नास्ति, अतः अत्र अयं क्यं न भवति। अभूततद्भावश्च अस्माभिः तद्धितेषु सुष्ठु पठितः। ततः सुमनस् शब्दमादाय महान् एव कश्चन विचारः अत्र आरब्धः। तत्र उक्तं यत् सुमनस् अस्य सलोपः सुमनायते। ततः लङादिषु सुमनस् सुमनाय इति क्यङन्तस्य उपसर्गसमानाकारकात् सु एतस्मादपि पूर्वम् अडागमः भवतु वा अथवा ततः परम् अडागमः भवतु वा इत्यत्र विचारः आरब्धः। तत्र च सिद्धान्तपरतया अस्माभिः ज्ञातं यत् चुरादौ सङ्ग्रामशब्दपाठः ज्ञापकः भवति, यत्
उपसर्गसमानाकारकं पूर्वपदं धातुसंज्ञाप्रयोजके प्रत्यये चिकीर्षिते पृथक् क्रियते नाम धातूनां सन्दर्भे एषः कश्चन विशेषः सिद्धान्तः पठितः। तस्मात् असुमनायता इति न परन्तु स्वमनायता इत्यादीनि एव लङादिषु रूपाणि भवन्ति इत्युक्तम्। ततः उदुपसर्गपूर्वकतया अपि अस्माभिः रूपाणि पठितानि। उन्मनायते, उदमनायता इत्यादीनि। इति एतावत्पर्यन्तं मूलग्रन्थः पठितः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। सकृत् पठित्वा किञ्चित् पौर्वापर्यसम्बन्धं व्याख्यायाः संस्थाप्य अग्रे गमिष्यामः। धातुसंज्ञाप्रयोजके इति क्विबादाविति शेषः पृथक् क्रियते इति, तथा च न तस्य धातुसंज्ञाप्रवेशाः इत्यर्थः। ततः किमित्यत आह तेनेति सम् इत्यस्य धातुसंज्ञा प्रवेशाभावेन इत्यर्थः। तथा च सुमनश्शब्दात् आचारक्विपि विवक्षिते मनश्शब्दमात्रस्य धातुत्वात् ततो लङि मनश्शब्दस्य एव अङ्गत्वात् ततः प्रागेव अट् न तु सुमनस् इति समुदायात् प्रागित्यर्थः। एतेन सङ्ग्रामयतेरेव सोपसर्गात् नान्यस्मादित्यादिभाष्यं भृशादिभ्य इति सूत्रस्थं व्याख्यातम् इति बोध्यम्। उन्मनायते भृशादित्वात् क्यङि सलोपः। लुङादिषु तत्र तत्र च सर्वाणि रूपाणि अस्माभिः साधितानि। एतावत् पर्यन्तः व्याख्यायाः भागः पठितः। आहत्य एतावांश्च विशेषः गते 10मे पाठे अस्माभिः तत्र पठितः। अयम् अस्मत्क्रमे 10मः पाठः नामधातुप्रकरणस्य प्रवृत्तः अभूत्। अधुना तावत् अस्माकं क्रमे 11 पाठः नामधातुप्रकरणस्य आरब्धो भवति। तत्र अग्रे पठामः। व्याख्याता कथयति एवञ्चेति। मूले पङ्क्तिः द्रष्टव्या, परन्तु एतावत्पर्यन्तं विशेषसिद्धान्तः अस्माभिः यः विचारितः तमपि बुद्धौ स्थापयेम। यतः तदाधारीकृत्य एव इतः अग्रे विचाराः उच्यमानाः सन्ति। एवञ्चेति मूले उच्यते खलु किम्? एवञ्च अवागल्भता अवागल्भिष्टा इत्यादौ अपि एतस्य पृथक् करणं बोध्यम् इति। अवागल्भादयः शब्दः क्विबन्ताः खलु साधिताः पूर्वमस्माभिः, रूपाणि चापि उक्तानि खलु। तत्रापि एषा शङ्का स्यात्, अवगल्भ इति शब्दः अस्ति, अवगल्भ इति शब्दात् खलु क्विप् उक्तः, तर्हि अवगल्भ इति प्रकृतिः अथवा अङ्गं, तर्हि अवगल्भ इति समुदायात् प्राक् तत्र आडागमः एव खलु स्यात्। आवगल्भत् इत्यादीनि रूपाणि स्युः खलु इति चेत् तथा न। अत्रापि उपसर्गसमानाकारकं पूर्वपदं पृथक् क्रियते, ततः परतः एव गल्भ इत्यादिकस्य अडागमः। ततः सवर्णदीर्घादिकं कृत्वा अवागल्भता अवागल्भिष्टा इत्यादीनि रूपाणि भवन्ति इति भावः। व्याख्यातारमपि पश्यामः किं कथयति सः अग्रे। एवञ्चेति एवम् उक्तरीत्या आचारे वगल्भक्लीबवहोडेभ्यः
क्लीबहोडेभ्यः क्विबा वक्तव्यः इति क्विविधावपि अव इत्यस्य पृथक्करणात् गल्भशब्दात् प्रागेव अड् इत्यर्थः, नाम अडागमः इत्यर्थः। वस्तुतः तत्र एषः विचारः अवगल्भ इति शब्दविषये एव अस्ति, अन्यत्र तु उपसर्गः न प्रयुक्तः खलु। अन्यत्र नाम क्लीब अपि च होड् इत्यत्र। अग्रे कथ्यते। इदानीम् अग्रे कश्चन पुनः विशिष्टः विचारः अत्र वर्तते। अवधानेन सः सर्वोऽपि विचारः श्रोतव्यः। एतत् सम्बद्ध एव तथा। नाम अत्र यथा अस्माभिः अधुनैव नियमः उक्तः खलु, ज्ञापकबलात् उपसर्गसमानाकारकं पूर्वपदं धातुञ्ज्ञाप्रयोजके प्रत्यये चिकीर्षते पृथक् क्रियते। तत्र पुनः अपि कश्चन परिष्कारः अथवा एतत् सम्बद्धः कश्चन अन्यः नियमः उच्यमानः वर्तते। तत्र आदौ व्याख्यात्रा या अवतरणिका निबध्यमाना अस्ति सा सावधानं श्रोतव्या, अवगन्तव्या। ततः मूले अग्रिमा या पङ्क्तिः वर्तते तस्याः स्फुटता भविष्यति। व्याख्याता कथयति, ननु आ ऊढ ओढः कुगति इति समासः। कुगतिप्रादयः सम्यक्। नाम आ इति अत्र एकं पदं भवति, उपसर्गसमानाकारकम्। ऊढ इति तु वः प्रापणेति धातोः क्तान्तं भवति, पूर्वमस्माभिः साधितम् अस्ति इदं प्रादुहोडोढेशेषेषु इत्यादिषु। कुगतिप्रादयः इति समासः। सम्यक्। आ ऊढ अनयोः नाम अत्र गुणः जायते, अतः ओढः इति सिद्ध्यति। ओढ इति शब्दे आङ् उपसर्गोऽपि अस्ति खलु, तत्र अवधानं कुर्वन्तु। अग्रे कथयति, अस्मात् भृशादित्वात्, नाम ओढ इति यः शब्दः वर्तते, एवं खलु। तत्र भृशादिगणे भृशशीघ्रचपलपण्डित एवं ओढ इति शब्दः यदि नापि दृश्यमानः वर्तते तर्हि तस्य आकृतिगणत्वं स्वीकर्तव्यं स्यात्। तदा एव अत्र व्याख्यातुः भृशादित्वात् तत्र प्रत्ययविधानं, नाम क्यङ् प्रत्ययविधानं यदुच्यमानं वर्तते तत्सङ्गतं स्यात्। अस्तु, कथयति, अस्मात् नाम ओढ इति शब्दात् भृशादित्वात् क्यङि ओढायते इति रूपं। नाम ओढ या अकृसार्धातुकयोर्दीर्घः ओढाय इति क्यङन्तः नामधातुः, तस्मात् ओढायते इत्यादीनि क्रियापदानि भवन्ति इत्यर्थः। कथयति इत्यादिरूपं। कथयति अत्रापि आङो धातुसंज्ञा प्रवेशो न स्यात्, एवं खलु। नाम यः आङ् अस्ति अत्र ओढायते, ओढ इति शब्दे आङ् इति दृष्टः खलु, एवं किल। अतः अत्रापि यदुक्तं खलु, किम् उपसर्गसमानाकारकं पूर्वपदं धातुसंज्ञा प्रयोजके प्रत्यये चिकीर्षिते पृथक् क्रियते, तर्हि प्रकृते अपि आङः धातुसंज्ञा प्रवेशः न स्यात्, एवं खलु। तर्हि तेन का आपत्तिः? यदि आङः धातुसंज्ञायां प्रवेशः न स्यात् तर्हि अनिष्टता का? काचित् अनिष्टता अस्ति वा न वा इति अग्रे विचार्यते। आदौ क्रियापदमाश्रित्य एव विचार्यते। पश्यन्तु, तत्र यद्यपि लङि ऊढशब्दात् वा आङः प्राक् आटीनरूपे विशेषः, उभयथापि औढायता इति रूपं सिद्धमेव। नाम लङि
तत्र ओढाय इत्यत्र वयं ऊढशब्दात् पूर्वम् आडागमं कुर्मः, अथवा ओढाय इति सङ्घातात् पूर्वम् अथवा समुदायात् पूर्वम् आडागमं कुर्मः। उभयतापि रूपम् औढायत इति लभ्यते एव। एवं खलु? पश्यन्तु एकवारं विचिन्त्य। उपसर्गं पृथक् कृत्वा आदौ पश्यन्तु। आ, आट्, ऊढ, ऊढाय, आटश्च वृद्धिः, आ औढाय, पुनः वृद्धिः, औढाय नाम आ औढाय इत्यनयोः अपि वृद्धिः, औढाय। यदि पृथक् न क्रियते, ओढाय इति समुदायस्य एव साक्षात् आडागमः अजादित्वात् क्रियेते आडजादीनाम् इत्यनेन, तदापि वृद्धौ औढाय इति रूपं भवत्येव खलु? एवं खलु? अत एव यद्यपि इति कृत्वा आरब्धवान्। नाम यद्यपि ऊढशब्दाद् वा आङो वा प्राक्, नाम ऊढशब्दात् पूर्वम् अथवा आङः वा पूर्वम् आटि न रूपे विशेषः, नाम आटि कृते रूपे विशेषः न भवति। उभयथापि औढायत इत्येव रूपं सिद्धमेव, नाम औढायत इति रूपं सिद्ध्यत्येव, क्लेशो नास्ति। एवं खलु? तर्हि किमर्थं पूर्वं शङ्कितं यत् अत्रापि आङो धातुसंज्ञा प्रवेशः न स्यात् इति चेत् विषयः तत्र आगमिष्यति। कथयति तथापि ओढाय इति ज्ञन्तात्, ओढाय इति ज्ञन्तं साधितं खलु? क्त्वा प्रत्यये, अपि च ओढाय इति कथं साधितम् इत्यपि बुद्धौ भवेत्। आङ् उपसर्गपूर्वकात् ऊढ इति तत्र शब्दः यः तत्र गुणे कृते ओढ इति जायते, तस्मात् ज्ञन्तात् ओढाय इति नामधातुः साधितः अस्ति। अतः कथयति तथापि ओढाय इति ज्ञन्तात् क्त्वा प्रत्यये, क्त्वा प्रत्ययः क्रियते, अतो लोपे का स्थितिः जायते? ओढाय त्वा, ओढायित्वा, तत्र इडागमः अपि भवति। ओढायित्वा इत्येव इष्यते। रूपं किम् इष्यते? ओढायित्वा इत्येव इष्यते। सम्यक्। अत्र क्ञङि चिकीर्षिते उक्तरीत्या, उक्तरीतिः का? उपसर्गसमानाकारकं पूर्वपदं धातुसंज्ञाप्रयोजके प्रत्यये चिकीर्षते पृथक् क्रियते। उक्तरीत्या पृथक्करणे पृथक् कृतस्य आङः कुगतिप्रादयः इति त्वाप्रत्ययान्तेन समासे सति, समासेन पूर्वेक्तो ल्यपु इति ल्यप् स्यात्। ततः ओढायित्वा इति न स्यात्, ओढाय इति किमपि अनिष्टं रूपं स्यात्, यतः आङ् उपसर्गः अस्ति अत्र। यदि पृथक् करिष्यते कुतिप्रादयः इति समासप्रसङ्गे सति, ततः नाम त्वाप्रत्ययान्तेन समासे सति, ततः समासेन पूर्वेक्तो ल्यप् इत्यस्ति खलु? यद्यपि इदं सूत्रम् अस्माभिः एतावता न पठितमस्ति, अग्रे पठिष्यते, तथापि तत्र प्रकरणे अस्माभिः अस्य पर्याप्ततया श्रवणं कृतम् अस्ति। अपि च सामान्येन भवद्भिः श्रुतमपि स्यात्, उपसर्गः यदि पूर्वपदत्वेन भवति तर्हि, अथवा उपसर्गसमानाकारकं पूर्वपदं यदि भवति तर्हि त्वास्थाने ल्यप् भवति इति। गत्वा, आगत्य इत्यादीनि रूपाणि तद्वद् अत्रापि स्यात्, परन्तु प्रकृते ओढाय इति न, ओढायित्वा इत्येव प्रयोगः अपेक्षितः अस्ति। तर्हि यज्ञापकम् उक्तं तज्ज्ञापकं यदि अत्र प्रवर्तेत तर्हि प्रकृतेपि समासे सति समासेन पूर्वोक्तो ल्यप् इति ल्यप् स्यात् इति
तर्हि कथं निवारणम् अस्य ल्यपः निवृत्तिः कथं? ल्यपः निवृत्तिः एकेन एव उपायेन भवितुम् अर्हति, यदि अत्र उपसर्गसमानाकारकं यत् पूर्वपदमस्ति तत् पृथक् न क्रियते। धातुत्वेन एव धातावेव तस्यापि अन्तर्भावः क्रियते। धातावेव अन्तर्भावः यदि करिष्यते तर्हि तु त्वः ल्यप् न भविष्यति समासप्रसङ्गाभावात्। एवं खलु? यदि पृथक् करिष्यते तर्हि तु समासप्रसङ्गोऽपि उपस्थितः भविष्यति। तथा चेत् समासेन पूर्वेक्तो ल्यपु इत्येतस्यापि तत्र प्रवर्तनं भविष्यत्येव। एवं खलु? अतः तत्र उपायाः उच्यन्ते अग्रे। ज्ञापकञ्च सजातीयविषयम् इति। ज्ञापकञ्च सजातीयविषयमिति मूले उक्तं। तदेव उपपादयति। नाम सजातीयेषु ज्ञापकं प्रवर्तते इति उच्यते, अन्यत्र न प्रवर्तते। नाम यथा अस्माभिः पूर्वं क्रियापदानि आश्रित्य स्वमनायता इत्यादिषु इदं ज्ञापकं स्वीकृतं, तादृशे एव स्थाने इदं ज्ञापकं प्रवर्तेत। त्वान्तानां सन्दर्भे इदं ज्ञापकं न प्रवर्तेत इति उच्यते। तदेव व्याख्याता कथयति, तदेव उपपादयति। तेनेति, तेन पश्यन्तु मूले पङ्क्तिम् आदौ पठामः। तेन यत्र उपसर्गस्वरूपं सकलं श्रूयते नत्वादेशेन अपहृतं तत्रैव पृथक्कृतिः इति। एवं खलु? नाम यथा तत्र सङ्ग्राम इति शब्दे उपसर्गः सम्यक्तया पूर्णतया श्रूयते। एवं खलु? तद्वत् यत्र यत्र उपसर्गः पूर्णतया सम्यक्तया श्रूयमाणः वर्तते उपसर्गः, तत्रैव ज्ञापकस्य प्रवृत्तिः। अन्यत्र यत्र उपसर्गः न सम्यक्तया तस्य वास्तविकं स्वरूपमेव न दृश्यमानं वर्तते, सकलतया श्रवणमेव न जायमानं वर्तते, तत्र ज्ञापकस्य प्रवृत्तिः न। यतोहि सजातीयत्वं न भवति, विजातीयत्वं जायते। सजातीयत्वं तत्रैव यथा यत्र सङ्ग्राम इति ज्ञापकम् आदाय तज्ज्ञापकस्थले सम् इति उपसर्गस्य पूर्णतया श्रवणं जायते। तत्र यद्यपि सम् इति उपसर्गस्य मकारस्य अनुस्वारः वा परसवर्णत्वं वा भवति, परन्तु श्रवणं तु पूर्णतयैव तद् अङ्गीक्रियते। एवं खलु? तदेव व्याख्यातौ कथयन्नस्ति। चुरादौ सङ्ग्रामयुद्धे इति संग्रहणस्य उक्तार्थे पृथक्करणे ज्ञापकस्य सजातीयविषयकत्वाश्रयणेन यत्र उपसर्गस्वरूपम् अविकृतं श्रूयते, न तु एकादेशेन अपहृतं। यथा प्रकृते ओढाय इत्यत्र एकादेशेन उपसर्गस्य किञ्चन स्वरूपम् अपहृतं वर्तते। आ इति रूपेण न श्रूयते। यथा सङ्ग्राम इत्यत्र सम् स्पष्टतया श्रूयते, तद्वत् तत्र नास्ति। तत्रैव उपसर्गस्य पृथक् कृतिरिति विज्ञायते इत्यर्थः। एवं खलु? कथयति सङ्ग्रामे संग्रहणस्य ज्ञापकस्य एवं विधत्वादिति भावः। ततः किमित्यत आह एवं चेति। मूले पङ्क्तिः पठनीया। एवञ्च आ ऊढ ओढः स इव आचर्य ओढायित्वा इति भवति इति भावः। एवं खलु? ओढायित्वा इदं व्याख्याता अग्रे पुनः कथयति। ओढशब्दात् भृशादित्वात् क्यङि ओढाय इत्यस्मात् क्यङन्तात् क्त्वाप्रत्यये अधोलोपे रूपम् अत्रेति। मूले पश्यन्तु। अत्र तर्हि अयं विशिष्टः नियमः स्फुटः जातः खलु? नाम
यत् पूर्वं पठितम् उपसर्गसमानाकारकं पूर्वपदं धातुन्याप्रयोजके प्रत्ययचिकीर्षते पृथक् क्रियते। तत्र इतोपि नियमान्तरम् अस्ति यत् यत्रोपसर्गस्वरूपं सकलं श्रूयते नत्वादेशेन अपहृतं तत्रैव पृथक् कृतिः इति। समीचीनम्। अत्र अग्रे कथ्यते अत्र उन्मनाय्य अवगल्भ्य इति वन्न ल्यप् इति तद्वत् ल्यप् न भवति। कुतः? यतोहि तत्र तु उपसर्गश्रवणं स्फुटम् अस्ति खलु इति तदेव व्याख्याति। अत्र न ल्यवित्यन्वयः कथयति ज्ञङि विवक्षिते आङः एकादेशेन अपहृतत्वेन पृथक्करणाभावे सति तस्य आङः त्वा प्रत्ययान्तेन समासाभावान् न ल्यविति भावः। समीचीनम्। उन्मनाय्य अवगल्भ्य इति वदिति व्यतिरेकदृष्टान्तः। अयं व्यतिरेकदृष्टान्तः वर्तते। एवं खलु यत्र दृष्टान्तस्य यत्र नियमस्य उदाहरणस्य सूत्रस्य वा प्रवृत्तिर्नास्ति तन्मुखेन बोधनं तादृश उदाहरणं पुरस्कृत्य बोधनं तादृश उदाहरणं तद् व्यतिरेकदृष्टान्तः इत्युच्यते। तत्र कथयति उन्मनस्य शब्दात् भृशादित्वादाचारे क्यङि सकारलोपे अकृतसार्वधातुकयोर्दीर्घः इति दीर्घे उन्मनाय इत्यस्मात् क्तोल्यपि अतो लोपे उन्मनाय इति रूपम्। एवञ्च अग्रे कथयति अवगल्भशब्दात् आचारे अवगल्भेति क्विबन्तात् क्तोल्यपि रूपम्। कथयति अत्र उदित्यस्य अव इत्यस्य च उपसर्गस्वरूपस्य अनपहृतत्वेन अत्र यथा आङः ओढाय इत्यत्र अपहारः जातः स्वरूपस्य तद्वत् अत्र न जातः वर्तते अपहारः। न अपहृतत्वेन अनपहृतत्वेन क्यङि क्विपि च विवक्षिते पृथक् कृततया तयोः त्वान्तेन समासे सति ल्यबुचितः। एवं खलु इह तु ओढायित्वा इत्यत्र न तथेति व्यतिरेकदृष्टान्तोऽयं ज्ञापकस्य अस्तु इति प्रतिपादितं। तर्हि भेदः अत्र स्पष्टः भवति। नाम तदेव इदं ज्ञातं भवति यत्र उपसर्गस्य तत्र सकलं रूपं श्रूयते अविकृतं रूपं श्रूयते तत्रैव तस्य पृथक्करणं यत्र तु उपसर्गस्य विकृतं रूपम् असकलं वा रूपं श्रूयते तत्र तु पृथक्करणं न इत्युच्यते। एवं खलु इदानीमग्रे उच्यते तत्र शङ्क्यते आदौ तु सा शङ्का व्याख्यायां नास्ति परन्तु अहम् उपस्थापयन्नस्मि। ज्ञापकस्य सजातीयत्वं यत् स्वीकृतं तत्र किमपि प्रमाणम् अस्ति वा? केन आधारेण ज्ञापकस्य सजातीयत्वम् अत्र स्वीक्रियते? ज्ञापकस्य सजातीयत्वस्य स्वीकारे किमपि विनिगमकं किमपि वचनं वा अस्ति यदि तर्हि इतोपि एषः विषयः दार्ढ्यं गच्छति। तदेव कथयति अग्रे ज्ञापकस्य सजातीयत्वे प्रमाणं दर्शयति। प्रमाणं कथयन् अस्ति। किं ज्ञापकस्येति मूले द्रष्टव्यं। ज्ञापकस्य विशेषविषयत्वे षाष्ठवार्तिकं तद्भाष्यञ्च प्रमाणम् इति। षष्ठाध्यायस्थं वार्तिकं तद्वार्तिकगतञ्च भाष्यं प्रमाणं भवति। एवं खलु तर्हि षष्ठे भवं षाष्ठं यद् वार्तिकं वर्तते किं तद् वार्तिकं तत्र कथयति व्याख्याता
षाष्ठं वार्तिकं दर्शयति। उस्योमाङ्क्ष्विति तत्र वार्तिकं पठनीयं मूले। उस्योमाङ्क्ष्वाटः प्रतिषेधः इति। तत्र उस्योमाङ्क्षु इति सप्तम्यन्तं पदं भवति। आटः इति पञ्चम्यन्तं भवति। प्रतिषेधः इति प्रथमान्तं भवति। उस्योमाङ्क्षु इत्यत्र उसि ओम् आङ् येषां द्वन्द्वः भवति, अर्थात् अत्र इतरेतरयोगद्वन्द्वः भवति। तदेव व्याख्यात्र उक्तम्, उसि ओम् आङ् येषां द्वन्द्वः। समीचीनम्। व्याख्याता कथयति, षष्ठस्य प्रथमे पादे ओमाङोश्च इति सूत्रे इदं वार्तिकं पठितं। तद्व्याचष्टे नाम तद्व्याख्याति उस्योमाङोश्च परयोरिति मूले, नाम मूले स्वयं ग्रन्थकारेण वार्तिकस्य अर्थः कृतः वर्तते, द्रष्टव्यं। वार्तिकस्य अर्थः सम्यक् द्रष्टव्यः। अपि च सोऽपि विषयः बुद्धेः नापगच्छेत् यद् वयं सजातीयत्वं नाम ज्ञापकस्य सजातीयत्वं भवति इत्यस्य प्रमाणं वयं पठन्तः स्मः, अथवा ज्ञापकस्य सजातीयत्वं भवति इति प्रमाणयन्तः स्मः। सजातीयत्वं च कथं स्वीकर्तव्यम् इति सर्वं वयं पूर्वं दृष्टवन्तः, सुष्ठु पठितवन्तः। परन्तु तत्र विनिगमकं प्रमाणं किं तदधुना वयं पठन्तः स्मः इति भावः। तर्हि कथयति मूले, उस्योमाङोश्च, उसि ओमाङोः च नाम उसि परतः, उस् इति यदा परतः भवति तदा नैव, उसि इति यदा परतः भवति तदा, ओम् यदा परतः भवति तदा उसि ओमाङोश्च, आङ् च यदा परतः भवति तदा, सप्तमी अस्ति खलु अत्र, अतः परयोः आटः पररूपं नेत्यर्थः। ओमाङोश्च, ओमि आङि चात् परे पररूपं स्यात् इति पूर्वं सूत्रमस्माभिः पठितं वर्तते। एतेन अथवा अन्यैः विधिभिः प्राप्तं यत् पररूपं तत् अत्र पररूपं न भवति इति। तर्हि एतद् वार्तिकस्य नाम अयं वार्तिकस्य अर्थो भवति। अधुना तत्र वार्तिकस्य यानि उदाहरणानि मूले प्रदत्तानि सन्ति तानि सम्यक् ज्ञातव्यानि। ततः परं वक्ष्यते अग्रे, नाम कथम् अयं प्रसङ्गः ज्ञापकस्य सजातीयत्वे प्रमाणं भवति इति कथयति। एङिपररूपम् इत्यतः पररूपग्रहणानुवृत्तिं मत्वा आह पररूपं नेति, नाम सूत्रार्थः वार्तिकार्थः कथं सम्पन्नः इति कथयति व्याख्याता। अग्रे कथयति, उसि तावदुदाहरति औस्रीयत्, मूले औस्रीयत् इति अस्ति खलु, तद् उदाहरणम् अत्र प्रस्तुवन् अस्ति ग्रन्थकारः। सम्यक्। तत्र व्याख्याता कथयति, उस्राम् आत्मनः ऐच्छत्। उस्रा कश्चन गोविशेषः, गोः भेदः। कथयति, उस्राम् आत्मनः ऐच्छत् इत्यर्थे सुप आत्मनः क्यच् इति क्यजन्तात् लङि। तर्हि का स्थितिः जाता, उस्रा य, एवं खलु, उस्रीयशब्दात् नाम क्यचि परतः तत्र ईत्वमपि भवति, उस्रीय इति जायते, एवं खलु। उस्रीयशब्दात् अङ्गात् प्राक् आटि कृते, एवं खलु। अङ्गं किम्, उस्रीय इति अङ्गं वर्तते, आटि कृते आट् इति भवति।
तर्हि आ उस्रीय इति जातं। कथयति उस्य पदान्तात् इति अस्माभिः पूर्वं पठितम् अस्ति खलु, उसि अपदान्तात्। सम्यक्। इति पररूपं प्राप्तम् अनेन निषिध्यते। पररूपं प्राप्तम्, अतः तदनेन निषिध्यते। पररूपं नापेक्षितं। पररूपस्य निषेधः यदि जातः तर्हि वृद्धिः भवति, अतः औस्रीयत् इति जायते। तिप् भवति, तस्य इतश्चैतन्येन इकारलोपः भवति इति। सम्यक्। अपि च तत्र वार्तिके उस्योमांक्षु इत्यत्र उसि इत्यत्र सप्तम्याः अलुक् अवगन्तव्यः। सूत्रार्थकरणसमये अपि सूत्रार्थकरणसमये तु पृथक् पृथक् उक्तम्। उसि ओमाङोः च, परन्तु उस्योमांक्षु इति तु एकमेव पदं खलु, अतः तत्र उसि इति सप्तमी अस्ति। उसि ओम् आङ्, तत्र सप्तम्यन्त, नाम मूलतः तत्र उस् इति अस्ति, अतः तत्र अलुक् अवगन्तव्यः। अन्यथा उसोमाङोश्च उसोमांक्षु इति खलु वदेत् वार्तिके, अतः तद् अस्माभिः स्वप्रज्ञया अवगन्तव्यं। सूत्रार्थकरणसमये तु स्पष्टमेव अस्ति। उसि इति पृथक् पदमस्ति, ओमाङोः च इति पृथक् कृत्वा सरलतया बोधितवान् अस्ति। अस्तु। तर्हि औस्रीयत् इति रूपं सिद्धं खलु। अस्य लडादिषु तु तत्र उस्रायते उस्रायते उस्रायन्ते, परन्तु तानि सर्वाणि रूपाणि वयं न वदन्तः स्मः, यतोहि अत्र ज्ञापकस्य सजातीयत्वे प्रमाणं किम् इति प्रदर्श्यमानं वर्तते। तत्रापि लङि लुङि अथवा लृङि तत्र विचारः सम्भवति, परन्तु अत्र लङि विचारः क्रियमाणः वर्तते। अतः एकैकस्य रूपस्य अत्र सिद्धिः प्रकृते सिद्धान्तस्य अवगमनाय पर्याप्ता स्यात्। अस्तु। इदानीम् अत्र कश्चन इतोपि विषयः उच्यमानः वर्तते। किं नाम अग्रे पश्यन्तु। अर्थवदग्रहणपरिभाषा तु अनित्या। अस्याः पङ्क्तेः अपि अवगमनात् पूर्वम् अहम् अत्र पूर्वपक्षम् उपस्थापयामि। नाम उस्यपदान्तात् इत्यनेन कथं पररूपं प्राप्तं भवति भोः? उसि अपदान्तात् इति खलु उच्यते। तर्हि उस्यपदान्तात् इति तु कथयति अपदान्तात् अवर्णात् उसि परे पररूपमेकादेशः स्यात्। तत्र भिन्द्या उस् इत्यवस्थायां यदा उस् झेर्जुस् इति जायते, साक्षात् उस् इत्येव यदा परतः लभ्यते तदा खलु तत्र पररूपं भवति। भिन्द्युः इत्यादीनि रूपाणि साध्यन्ते, एवं किल। तर्हि अर्थवदग्रहणे नानर्थकस्य ग्रहणं। झेः स्थाने विहितः जुस्, तस्य अवशिष्यते यः उस्, तस्य एव अर्थवतः ग्रहणं स्यात्। उस्रीय इति क्यजन्तस्य नामधातोः एकदेशः उस् इति तु अनर्थकः। अतः अर्थवदग्रहणेन अनर्थकस्य ग्रहणम् इत्यस्याः प्रवृत्त्या प्रकृते पररूपमेव न प्राप्तं भवति। किं तस्य निषेधेन? अतः एतादृशशङ्का एवं किं तस्य निषेधेन? तस्य निषेधः यदि न प्रवर्तेत, नाम यदा पररूपमेव नास्ति तर्हि निषेधः व्यर्थः खलु, वा न वा? वार्तिकोक्तनिषेधः व्यर्थः खलु। इति चेत् नाम अस्य वार्तिकोक्तस्य एते नाम वार्तिके ये निषेधाः उक्ताः ते निषेधाः यदि न जायेरन् तर्हि अस्माभिः यः विचारः यः आरब्धः वर्तते, नाम ज्ञापकस्य सजातीयत्वं भवति, तर्हि तस्य विचारस्य पुष्टिः कथं स्यात् इति चेत् तत्र उच्यते अर्थवदग्रहणपरिभाषा त्वनित्या। सा तु अनित्या भवति भोः। कुतः? अस्मादेव भाष्योदाहरणात्।
भाष्ये उदाहृतमस्ति इदं किम् औस्रीयत् इति। तर्हि अस्मादेव भाष्योदाहरणात् सा परिभाषा अनित्या भवति। कथयति अन्यथा भिन्द्युरित्यादौ पररूपं न स्यात्। एवं खलु आगमसहितस्य युसः एव अर्थवत्वात् इति भावः। इदानीम् एषः युसः एव अर्थवत्वात् नाम आगमसहितस्य युसः एव अर्थवत्वात् इति कथं कथयन्नस्ति। आगमस्तु लिङि तत्र यासुट् इति भवति खलु, अतः तत्सहितस्य एषः कथयन्नस्ति वा इति तदेव। अन्यथा भिन्द्युः इत्यादौ पररूपं न स्यात्, आगमसहितस्य युसः एव अर्थवत्वादिति भावः। एवमेव सङ्गतिः अस्ति, अत्र सम्यगेव उक्तमस्ति। एवं खलु, नाम तत्र आगमोऽपि भवति खलु, यासुड् इति आगमः, तस्यैव या इति तस्यैव अतो येयः इत्यादि भवति खलु। एवं खलु, अतः पररूपं न स्यात् यदि सा परिभाषा आश्रीयेत इति। अतः सा परिभाषा अनित्या अस्ति इत्येव तत्र तस्याः परिभाषायाः अनित्यत्वे इतोपि उपोद्बलकं प्रदत्तं वर्तते, तावदेव। भाष्योदाहरणं तु प्रमाणं भवत्येव, परन्तु भिन्द्युः इत्यादौ अपि पररूपं न स्यादिति आपत्तिः उच्यमाना वर्तते। यतोहि आगमसहितस्य एव तत्र अर्थवत्वम् अस्ति इति। अतः अर्थवदग्रहणेन अनर्थकस्य ग्रहणम् इत्यस्याः परिभाषायाः प्रकृते उपस्थितिर्न भवति इत्युच्यते। समीचीनं। ततः तर्हि एकम् उदाहरणं साधितम्, औस्रीयत्। इदानीम् ओमि परतः नाम आटः ओमि परतः पररूपं न भवति इत्येतस्य उदाहरणम् औङ्कारीयति इति उच्यमानं वर्तते। कथयति ओमि परत उदाहरति, औङ्कारीयति। कथयति ओङ्कारशब्दात् क्यजन्तात् औङ्कारीय इति जायते खलु, क्यजन्तः। अङ्गस्य आटीकृते आ ओङ्कारीय त् अर्थात् लङः तिप्सः। ओमाङ्गोश्चेति पररूपं प्राप्तम् अनेन निषिध्यते। सम्यक्। पररूपं निषिद्धं चेत् तत्र वृद्धिः भवति। अतः औङ्कारीयत् इति लङि रूपं भवति, प्रयोगः भवति। सम्यक्। अग्रे आङि उदाहरति औढीयत् इति। तत्र आ ऊढ ओढः, तस्मात् क्यजन्तात् लङि किं जायते नाम क्यजन्तः धातुः कः जायते, ओढाय दीर्घे सति लङि दीर्घे न, अत्र ईत्वमेव क्यचि च औढीय ओढीय इति जायते। क्यङि परतः तु भिन्नः विषयः। अस्तु, लङि अङ्गस्य ओढशब्दस्य आटीकृते का स्थितिः जाता, आ ओढाय। अस्तु, अङ्गं तु अत्र ओढ नास्ति, अङ्गं तु अत्र ओढीय इति अस्ति। एवं खलु। अतः एतद् द्रष्टव्यम्। ओढीय इति अङ्गम् अस्ति इति अहं चिन्तयामि। यदि मम दोषः स्यात् भवन्तः परिष्कुर्वन्तु। अस्तु, आटीकृते ओमाङ्गोश्च इति पररूपं प्राप्तं, नाम आ ओढीयत इत्यत्र ओमाङ्गोश्च इत्यनेन पररूपं प्राप्तम्, एतेन निषिध्यते, वार्तिकेन निषिध्यते। सम्यक्। अतः वृद्धिः भवति, औढीयत औढीयत् इति जायते। अग्रे कथयति उदाहरणत्रयम् इदं भाष्ये स्थितम्। इदानीम् इदम् उदाहरणत्रयमपि भाष्ये स्थितं वर्तते इति भावः। समीचीनम्। अग्रे कथयति तत्र यदि, इदानीम् अस्ति अग्रे मुख्यः विषयः।
अतः अवधानेन श्रोतव्यम्। अधुना वार्तिकं सर्वम् अवगत्य तदनन्तरम् इदानीम् अत्रैव समाधानं यद् वर्तते, नाम ज्ञापकस्य सजातीयत्वं कथं भवति तद् अधुना अत्र उच्यमानं वर्तते। कथयति तत्र यदि उपसर्गस्वरूपस्य एकादेशेन अपहारेऽपि पृथक्करणं स्यात् तर्हि क्यचि विवक्षिते आङ्ः पृथक्कृतौ सत्यां धातु बहिर्भूतात् ऊढशब्दात्, नाम औढीयत् इत्यत्र उच्यमानं वर्तते। धातु बहिर्भूतात् ऊढशब्दात् प्राक् आङ्ः परत्रा आटि सति पररूपस्य अप्रसक्तेः, नाम तथा चेत् पररूपमेव न स्यात् खलु। आङि पररूपप्रतिषेधो व्यर्थः स्यात्, तथा चेत् आङि परतः पररूपप्रतिषेधः व्यर्थः खलु, किं प्रयोजनं। कथयति उक्तज्ञापकस्य सजातीयविषयत्वे तु, यदि सजातीयविषयत्वं स्वीकुर्मः तर्हि तु अत्र आङः एकादेशेन अपहारात् पृथक्करणाभावात् ओढशब्दात् प्राग् आडागमे सति आङि पररूपप्राप्ते तन्निषेधोऽर्थवान् भवति। एवं खलु। अतः ज्ञापकस्य सजातीयविषयत्वे उस्योमाङ्क्ष्वाटः प्रतिषेधः इत्याङ्ग्रहणं इति वार्तिके आङ्ग्रहणम् औढीयत् इति तदुदाहरणपरभाष्यञ्च प्रमाणमिति भावः। ज्ञापक एवम् एतत् प्रमाणं भवति इति एकं प्रमाणम् उक्तं वर्तते। समीचीनम्। इदं सर्वमपि विवरणं तदेव यदा उस्योमाङ्क्ष्वाटः प्रतिषेधः इति वार्तिकं सुष्ठु यदा अवगतं भवति तत्रापि औढीयत इत्यत्र विचारः, औढीयत् इत्यत्र विचारः अवगन्तव्यः भवति। समीचीनम्। इदानीम् अग्रे कथयति ज्ञापकस्य सजातीयविषयत्वे प्रमाणान्तरमाह। अन्यदपि प्रमाणमस्ति बहु ज्ञापकस्य सजातीयत्वस्य ग्रहणे। एवं खलु। तत्र कथयति किमाह आटश्चेति चशब्देन इति मूले पङ्क्तिः पठनीया। आटश्च इति चशब्देन पुनर्वृद्धिविधानादिदं सिद्धम् इति षाष्ठे स्थितम्। व्याख्याता आटश्च इति चकारः पुनर्वृद्धिविधानार्थः, तथा च आटोचि वृद्धिरेव यथा स्यात् नान्यत् पररूपमिति लभ्यते इति षष्ठाध्याये ओमाङोश्च इति सूत्रे आटश्च इति सूत्रे च भाष्ये स्थितम् इत्यर्थः। एवञ्च एतद्वार्तिकप्रत्याख्यानपरः सौत्रश्चकारस्तदभाष्यञ्च अत्र प्रत्याख्यानपरः सौत्रः चकारः तदभाष्यञ्च अत्र ज्ञापकम् इत्युक्तं भवति। एवं खलु गृहीतं खलु। नाम कथम् आटश्च इति चशब्देन पुनः वृद्धिविधानात् इदं सिद्धं भवति इति। ज्ञापकस्य सजातीयत्वमेव स्वीक्रियते इति। एवं खलु इति प्रमाणान्तरं च अत्र प्रादायि ग्रन्थकारेण। नाम वार्तिकेन यदुक्तं तत् प्रकृते आटश्च इत्यत्र च एव सिद्धं भवति इति भावः। वार्तिकेन यद्यदुक्तं तत्तत्सर्वं नाम औढीयत् इत्येतस्य साधनाय खलु। एवं खलु। सः निषेधः अर्थवान् स्यात् इत्युक्तं खलु। परन्तु सः विशेषस्तु आटश्च इत्यनेनापि सिद्ध्यति। तर्हि वार्तिकगतः विषयः आटश्च इत्यनेन सिद्धः, तर्हि वार्तिकेन यज्ञापितं तदा आटश्च इत्यनेनापि ज्ञापितं भवति। किं ज्ञापकस्य सजातीयत्वम् इति भावः। एवं खलु इति कश्चन महानेव विशेषः प्रकृते अस्माभिः पठितः। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रिमं प्रत्ययं नामधातुसम्पादनाय
अग्रिमं प्रत्ययं पठामः। तदर्थञ्च सूत्रं व्याख्याता इङ्गितं करोति लोहितादिमूलपठने लोहितादिडाभ्यः क्यश् इति। समीचीनं। तत्र लोहितादिडाज्भ्यः इति पञ्चम्यन्तं पदं भवति। पञ्चमी विभक्ते बहुवचनं नैव लोहितादिडाज्भ्यः, एवं सम्यक्, लोहितादिडाज्भ्यः इति एकमेव पञ्चम्यन्तं पदं भवति। क्यश् क्यश् इति प्रथमान्तं पदं भवति। समीचीनं। तत्र भवत्यर्थे इति मूले सूत्रार्थे उक्तं खलु, लोहितादिभ्यः डाजन्ताच्च भवत्यर्थे क्यश् स्यात्। कुतः भवत्यर्थे इति अर्थः लभ्यते इति चेत् गतसूत्रं यत् पठितं सद्यः एव, भृशादिभ्यो भुव्यच्वेरलोपश्च हलः इत्यतः भुवि इति अनुवृत्तेरिति भावः। ततः इदम् अनुवर्तते इति भावः। समीचीनम्। अपि च प्रकृते कः अयं लोहितादिगणः, तत्रापि बुद्धिः कर्तव्या। समीचीनम्। इति चेत् अस्माभिः सर्वत्र लोहितादिक्तन्तेभ्यः इत्यत्र लोहितादिगणचर्चा कृता। तत्रापि ज्ञातमासीत् यत् लोहितादिगणः यः वर्तते सः गर्गाद्यन्तर्गणः, नाम गर्गादिषु एव अन्तर्भावः भवति। गर्गवत्स वाजासे संस्कृति इत्यादयः शब्दाः गर्गादिगणे आरभ्यन्ते खलु। तत्रैव मध्ये लोहितशंसितबभ्रुवल्गुमण्डु शङ्कुलिगु इत्यादयः शब्दाः वर्तन्ते खलु। अतः अयम् अवान्तरगणः भवति इति यः विषयः अस्माभिः पूर्वं पठितः सः मनसि स्थापनीयः। लोहितचरितनीलफेनमद्रम् इत्यादयः तत्र शब्दाः सङ्कल्यन्ते इत्यादयः अपि। अतः लोहितादिः कः इति बुद्धौ स्थापनीयः विषयः। समीचीनं। तर्हि लोहित आदौ येषान्ते लोहितादयः, लोहितादयश्च डाच च लोहितादिडाचः तेभ्यः लोहितादिडाज्भ्यः इत्येवं रीत्या अत्र विग्रहः ज्ञातव्यः। सम्यक्। अस्तु, लोहितादिभ्यः डाजन्तेभ्यः भवत्यर्थे क्यश् स्यात् इति प्रत्ययः पठितः। रूपाणि तु साधयिष्यन्ते, परन्तु ततः परम् इदानीं क्यश् इति एतस्मात् आत्मनेपदप्रत्ययः, नाम क्यषन्तात् आत्मनेपदप्रत्ययो वा परस्मैपदसंज्ञकः प्रत्ययो वा भवतु इति अग्रिमसूत्रद्वारा उच्यमानं वर्तते। नाम किं संज्ञकः प्रत्ययः क्यषन्तेभ्यः नाम धातुभ्यः स्यात् इति भावः। कथयति, सूत्रमस्ति वाक्यशः इति। तत्र वा इति अव्ययं भवति, क्यशः इति पञ्चम्यन्तं भवति। परस्मैपदमिति मूले उक्तं खलु, क्यषन्तात् परस्मैपदं वा स्यात्। कथयति, शेषात् कर्तरि परस्मैपदम् इत्यतस्तदनुवृत्तेरिति भावः। यतोहि प्राथमिकम् इदं सूत्रं भवति प्रथमाध्यायस्थम्। अतः परस्मैपदविधानमत्र विकल्पेन भवति, नाम पक्षे आत्मनेपदविधानमपि अत्र भवति इति भावः। समीचीनम्। अस्तु, तर्हि तत्र रूपाणि वदामः। व्याख्याता कथयति लोहितायति इति। कथयति अलोहितो लोहितो भवतीत्यर्थः। सम्यक्। अग्रिमं विचारमपि द्रक्ष्यामः। ततः पूर्वं रूपाणि अत्र वदामः। आदौ तत्र लटि परस्मैपदपक्षे वदामः। लोहितायति लोहितायतः लोहितायन्ति, लोहितायसि लोहितायत्थः लोहितायथ, लोहितायामि लोहितायावः लोहितायामः आत्मनेपदपक्षे।
लोहितायते लोहितायेते लोहितायन्ते लोहितायसे लोहितायेथे लोहितायध्वे लोहिताये लोहितायावहे लोहितायामहे। तत्र लिटि आदौ परस्मैपदपक्षे वदामः। तत्र लोहितायां चकार लोहितायां चक्रतुः लोहितायां चक्रुः लोहितायां चकर्थ लोहितायां चक्रथुः लोहितायां चक्र लोहितायां चकार लोहितायां चक्र लोहितायां चक्रुव लोहितायां चक्रुव। भुविलिटि लोहितायां बभूव लोहितायां बभूवतुः लोहितायां बभूवुः लोहितायां बभूविथ लोहितायां बभूवत्थुः लोहितायां बभूव लोहितायां बभूव लोहितायां बभूविव लोहितायां बभूविम। असिलिटि लोहितायामास लोहितायामासतुः लोहितायामासुः लोहितायामासिथ लोहितायामासथुः लोहितायामास लोहितायामास लोहितायामासिव लोहितायामासिम। आत्मनेपदपक्षे लोहितायां चक्रे लोहितायां चक्राते लोहितायां चक्रिरे लोहितायां चकृषे लोहितायां चक्राथे लोहितायां चक्रुड्वे लोहितायां चक्रे लोहितायां चक्रिवहे लोहितायां चक्रिमहे। लुटि परस्मैपदपक्षे लोहितायिता लोहितायितारौ लोहितायितारः लोहितायितासि लोहितायितास्थः लोहितायितास्थ लोहितायितास्मि लोहितायितास्वः लोहितायितास्मः। आत्मनेपदपक्षे लोहितायिता लोहितायिता लोहितायितारौ लोहितायितारः लोहितायितासे लोहितायितासाथे लोहितायिताद्वे लोहितायिताहे लोहितायितास्वहे लोहितायितास्महे। लृटि परस्मैपदपक्षे लोहितायिष्यति लोहितायिष्यतः लोहितायिष्यन्ति लोहितायिष्यसि लोहितायिष्यत्थः लोहितायिष्यथ लोहितायिष्यामि लोहितायिष्यावः लोहितायिष्यामः। आत्मनेपदपक्षे लोहितायिष्यते लोहितायिष्येते लोहितायिष्यन्ते लोहितायिष्यसे लोहितायिष्येथे लोहितायिष्यद्वे लोहितायिष्ये लोहितायिष्यावहे लोहितायिष्यामहे। लोटि परस्मैपदपक्षे लोहितायतु लोहितायतात् लोहितायतां लोहितायन्तु लोहिताय लोहितायतात् लोहितायतं लोहितायत लोहितायानि लोहितायाव लोहितायाम। आत्मनेपदपक्षे लोहितायतां लोहितायेतां लोहितायन्तां लोहितायस्व लोहितायेथां लोहितायध्वं लोहितायै लोहितायावहै लोहितायामहै। लङि परस्मैपदपक्षे अलोहितायत अलोहितायताम् अलोहितायन् अलोहितायः अलोहितायतम् अलोहितायत अलोहितायम् अलोहितायाव अलोहितायाम। आत्मनेपदपक्षे अलोहितायत अलोहितायेताम् अलोहितायन्त अलोहितायथाः अलोहितायेथाम् अलोहितायध्वम् अलोहिताये अलोहितायावहि अलोहितायामहि। विधिलिङ्गि परस्मैपदपक्षे लोहितायेत् लोहितायेतां लोहितायेयुः लोहितायेः लोहितायेतं लोहितायेत लोहितायेयं लोहितायेव लोहितायेम। आत्मनेपदपक्षे लोहितायेत लोहितायेयातां लोहितायेरन् लोहितायेथाः लोहितायेयाथां लोहितायेध्वं लोहितायेय लोहितायेवहि लोहितायेमहि। आशीर्लिङ्गि परस्मैपदपक्षे लोहिताय्यात् लोहिताय्यास्तां लोहिताय्यासुः लोहिताय्याः लोहिताय्यास्तं लोहिताय्यास्ता लोहिताय्यासं लोहिताय्यास्व लोहिताय्यास्म। आत्मनेपदपक्षे लोहितायीषीष्ट लोहितायीषीयास्तां लोहितायीषीरन् लोहितायीषीष्ठाः लोहितायीषीयास्तां लोहितायीषीढ्वं लोहितायीषीय लोहितायीषीवहि लोहितायीषीमहि। लुङि परस्मैपदपक्षे अलोहितायीत् अलोहितायिष्टाम् अलोहितायिषुः अलोहितायीः अलोहितायिष्टम् अलोहितायिष्ट
अलोहितायुष्म अलोहितायुष्व अलोहितायुष्म आत्मनेपदपक्षे अलोहितायिष्ट अलोहितायिषाताम् अलोहितायिषत अलोहितायिष्ठाः अलोहितायिषाथाम् अलोहितायिड्भम् अलोहितायिषि अलोहितायिष्वहि अलोहितायिष्महि लृङि परस्मैपदपक्षे अलोहितायुष्यत् अलोहितायुष्यताम् अलोहितायुष्यन् अलोहितायुष्यः अलोहितायुष्यतम् अलोहितायुष्यता अलोहितायुष्यम् अलोहितायुष्याव अलोहितायुष्याम आत्मनेपदपक्षे अलोहितायुष्यत अलोहितायुष्येताम् अलोहितायुष्यन्त अलोहितायुष्यथाः अलोहितायुष्येथाम् अलोहितायुष्यध्वम् अलोहितायुष्ये अलोहितायुष्यावहि अलोहितायुष्यामहि इति इमानि रूपाणि अत्र भवन्ति। अत्र अन्ये ये विशेषाः सन्ति तान् अग्रे पठिष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। श्रौत्रार्हन्ति चणैरूण्यैर्महर्षिभिरहर्दिवन्तौष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च अस्माकं क्रमे नामधातुप्रकरणस्य अस्य 11 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।